श्री हनुमति स्तोत्रम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैष्टशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैष्टशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैष्टशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैष्टशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं
क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः
पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निर्यं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं
सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोति यत्र सन्देहं स याति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुगतं च सुरद्रुमं। पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोति यत्र सन्देहं स याति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुगतं च सुरद्रुमं। पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोति यत्र सन्देहं स याति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुगतं च सुरद्रुमं। पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं। नानारत्नसमायुक्त कुण्डलादिविभूषितं। सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोति यत्र सन्देहं
स यातीन्द्रियं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स यातीन्द्रियं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स यातीन्द्रियं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स यातीन्द्रियं ध्रुवम् नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं
क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्दिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निर्यं ध्रुवम् इति श्री व्यासतीर्थ विरचितं श्री हनुमति स्तोत्रम् श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।